श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीवरदराजपञ्चाशत् श्रीमान् वेङ्कटनाथायः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा ह्यदि। द्विरदशिखरिसीम्ना सद्भवान् पद्मयोनेः तुरगसवनवेद्यां श्यामलो हव्यवाहः कलशजलधि कन्यावल्लरी कल्पशाकी कलयतु कुशलं नः कोऽपि कारुण्यराशिः। यस्यानुभावमधिगन्तुमशक्नुवन्तो मुह्यन्तभुङ्गरो धियो मुनिसार्वभौमाः तस्यैव ते स्तुतिषु साहसमश्रुवानः क्षन्तव्य एष भवता करिशैलनाथ जानन्ननादिविहितान् पराधवर्गान् स्वामिन् भयात् किमपि वक्तुमहं न शक्तः। अव्याजवत्सल तथापि निरङ्कुशं मा वात्सल्यमेव भवतो मुखरीकरोति। किं व्याहरामि वरद स्तुतये कथं वा कद्यो तवत् प्रलुगसङ्कुचितप्रकाशः तन्मे समर्पय मतिं च सरस्वतीं च त्वामज्जसा स्तुतिपदैर्यदहं दिनोमि। मच्चक्रिमात्रगणने किमिहास्ति शक्यं शक्येन वा तव करीश किमस्ति साध्यं। यद्यस्ति साधय मया ददपि त्वया वा किं वा भवेद् भवति किञ्चिदनीहमाने। स्तोत्रं मया विरचितं त्वददीनवाचा त्वत्प्रीतये वरदयत्तदिदं न चित्रम्। आवर्जयन्ति हृदयं खलु शिक्षकाणां मञ्जूनि पञ्चरसकुन्तविजल्पितानि। यं चक्षुषाम विषयं हयमेधयज्वा द्रागीयसा सुचरितेन ददर्श वेद्याः तं त्वां करीश करुणा परिणामतस्ते भूतानि हन्त निखिलानि निशामयन्ति। तत्तत्पदैरुपहितेऽपि तुरङ्गमेधे शाक्रादयो वरदपूर्वमलब्धभागाः अध्यक्षिते मखपतौ त्वयि चक्षुषैव हैरण्यगर्भ हविषां रसमन्वभूमान् सर्गस्थिति प्रलय विभ्रम नाटिकायां शैलूषवद्विविधवेश परिग्रहं तां सम्भावयन्ति हृदयेन करीशधन्याः। संसारवारिनिधि सन्तरनैकपोतं प्राप्तोदयेषु वरद त्वदनुप्रवेशात् पद्मासनादिषु शिवादिषु कञ्चुकेषु तन्मातदर्शन विलोभितशे मुषिकाः तादम्यमूढमतयो निपतन्त्यधीराः। मध्ये विरञ्चि शिवयोर्विहितावताराः ख्यातोऽसि तत्समतया तदिदं न चित्रं। मायावशेन मकरादिशरीरिणं त्वां तानेव पश्यति करीश यदेष लोकः। ब्रह्मेति शङ्कर इतीन्द्र इति स्वराडि ध्यात्मेति सर्वमिति सर्वचराचरात्मन् हस्तीश सर्ववचसाम वसानसीमां त्वां सर्वकारणमुषण्यन्त पायवाचः। आशादिशेषु गिरिशेषु चतुर्मुखेष्व्याहता विधिनिषेधमयी तवाज्ञा हस्तीश नित्यमनुपाल नलङ्कनाभ्यां पुंसां शुभाशुभमयानि फलानि सूते त्रात्रापदे स्थितिपदं भरणं प्ररोहः छायाकरीश सरसानि फलानि च त्वं शाखागतत्रिदशबृन्द शकुन्तकानां किं नाम नासि महतां निगमद्रुमाणां। सामान्यबुद्धिजनकाश्च सदादिशब्दाः तत्त्वान्तरभ्रमकृतश्च शिवादिवाचः नारायणे त्वयि करीश वहन्यनद्यम् वर्तवृत्तिपरिकल्पितमैककण्ठ्यं सच्चिन्यन्त्य किल हैव विपक्षभूतं शान्तोदितं समवता हृदयेन धन्याः। नित्यं परं वरद सर्वगतं सुसूक्ष्मं निष्पन्दननन्दतुमयं भवतः स्वरूपम्। विश्वातिशायि सुखरूप यदात्मकस्त्वं व्यक्तिं करीश कथयन्ति तदात्मिकं ते येनाधिरोहति मतिस्त्वदुपासकानां सा किं त्वमेव तव वेति वितर्कडोलां। मोहन्धकार विनिवर्तन जागरूके दोषादिवापि निरवग्रहमेधमाने त्वत्तेजसि द्विरदशैलपते विमृष्टे श्लाघ्येत सन्तमसर्पव सहस्रभानोः रूढस्य चिन्
चिन्मयतया हृदये करीश स्तम्भानुकारी परिणामविशेषभाजः स्थानेषु जागृति चतुर्ष्वपि सत्त्ववन्तः शाखाविभागचतुरे तव चातुरात्म्ये नागाचलेश निखिलोपनिशं मनीषा मञ्चूजशिखामर कथं परिचिन्वतां त्वां तन्वीं ह्यदि स्फुरति कापि शिखा मुनीनां सौदामनीव निभृता नदमेर्कगर्भा औदन्वते महति सद्मनि भासमाने श्लाघ्ये च दिव्यसदने तमसः परिस्मिन् अन्तःकलेबरमिदं सुचिरं सुसूक्ष्मं जातं करीश कथमादरणास्पदं ते बालाकृतेर्वटपलाशमितस्य यस्य ब्रह्माण्डमण्डलमभूदु दुरैकदेशे तस्यैव तद्वरदहन्त कथं प्रभृतं वाराहमास्ति तवतो वपुरुभूतं ते भक्तस्य दानवशिशोः परिपालनाय भद्रां नृसिंहकुहनामदि जग्मुषस्ते स्तम्भैकवर्जमधुनापि कटीशनूनं त्रैलोक्यमेतदखिलं नरसिंहगर्भं क्रामन् जगत्कपटवामनतामुपेतः त्रेधा करीश स भवान् निददे पदानि अद्यापि जन्तव इमे विमलेन यस्य पादोदकेन विधृतेन शिवा भवन्ति येनाचलप्रकृतिना रिपुसङ्घयार्ति वारां निधिं वरदपूर्वमलङ्घयस्त्वं तं वीक्ष्य सेतुमधुनापि शरीरवन्तः सर्वे षड्मे बहुलं जलधिं तरन्ति इत्थं करीश दुरपह्य दिव्यभव्य रूपान्वितस्य विबुधादि विभूतिसाम्यात् केचिद्विचित्रचरितान् भवतोऽवतारान् सत्यान् दयापरवशस्य विदन्ति सन्तः सौशील्य भावितधिया भवता कथञ्चित् सच्चादितानपि गुणान् वरदत्वदीयान् प्रत्यक्षयन्त्यविकलं तव सन्निकष्टाः प्रत्युपत्युस्त्विषामिव पयोधवृतान् मयूखान् नित्यं करीश तिमिराविलदुष्टयोऽपि सिद्धाञ्जनेन भवतैव विभूषिताक्षः पश्यन्त्युपर्युपरि सच्चर तामदृश्यं मायानिगूढमनपाय महानिधिं त्वां सद्यस्यजन्ति वरद त्वयि बद्धभावाः पैतामहादिषु पदेष्वभावबन्धं कस्मै खद्वदेत सुखसञ्चरणोत्सुकाय कारागृहे कनकशृङ्गलयापि बन्धः हस्तीशदुःखविषदिग्धफलानुबन्धी ब्रह्मकीटमपराहत संप्रयोगे दुष्कर्मसञ्चयवशा दुरतिक्रमेण प्रत्यस्रमञ्जलिरसौ तव निग्रहाश्रे तद्भक्तिपोतमवलम्बितुमक्षमाणां पारं परं वरद गन्तुमनीश्वराणां स्वैरं निलङ्घीषतां भववारिराशिं त्वामेव गन्तुमसि सेतुरभङ्गुरस्त्वम् अष्टान्तसंसरणधर्मणि पीडितस्य प्रान्त्यस्य मे वरद भोगमरीचिकासु जीवातु रस्तु निरवग्रह मेधमानः देवत्वदीय करुणामृत दुष्टिपातः अन्तःप्रविश्य भगवन्नखिलस्य जन्तोः आसेदुस्तव करीश भृशं दवीयान् सत्यं भवेयमधुनापि स एव भूयः स्वाभाविकी तव दया यदि नान्तरायः अज्ञातनिर्गममनागमवेविदिनं माम् अन्धं न किञ्चिदवलम्बनमश्रुवाणम् एतामतिं गमयितुं पदवीं दयालोः श्लेषाश्वने शनयनेक इवाति भारः भूयोऽपि हन्त वसतिर्यदि मे भवित्री याम्यासु दुर्विषहवृत्तिषु यातनासु सम्यक् भविष्यति ततः शरणागतानां संरक्षितेति बिरुदं वरदत्वदीयं पर्याकुलं महति दुःखपयोनिधौ मां पश्यन् करीश यदि जोषमवस्थितस्त्वं स्वारे क्षणेऽपि मिशति त्वयि निर्निमेषं पारे करिष्यति दया तव दुर्निवारा किं वा करीश कृपणे मयि रक्षणीये धर्मादिब्राह्मसहकारि वेशनेन नन्वस्ति विश्वपरिपालन जागरूकः संकल्प एव भवतो निपुणः सहायः निर्यन्त्रणं परिणमन्ति न यावदेते नीरन्द्र दुष्कृत भवा दुरितप्ररोहाः तावन्न चेत त्वमुपगच्छसि शार्गदन्वा शक्यं त्वयापि न हि वारयितुं करीश यावन्न पश्यति निकामं मर्शनो मां
భృభుంగభీషణకరాలు ముఖకృతాంతః తావత్ పతంతు మయి తే భగవాన్ దయాళోః ఉన్నిద్రపద్మకలికామధురా కటాక్షాః సత్వం స ఏవ రభసో భవదోపవాక్యః చక్రం తదేవ శితధారమహం చ పాల్యః సాధారణే త్వయి కరీష సమస్తజంతోః మాతంగమానుషభిధాన విశేషహేతుః నిర్వాపయిష్యతి సదా కదా కరిశైలధామన్ దుర్వారకర్మ పరిపాకమహాద వాగ్రీం ప్రాచీన దుఃఖమపి మే సుఖయంత్రివత్వత్ పాదారవింద పరిచార రసప్రవాహः ముక్త స్వయం సుకృత దుష్కృత శృంగలాభ్యాం అర్చిర్ముఖైరధికృతైరతివాహితాద్వా స్వచ్ఛంద కింకరతయా భవతః కరీష స్వాభావికం ప్రతిలభేయ మహాధికారం త్వం చేత్ ప్రసీదసి తవాస్మి సమీపతశ్చేత్ త్వయ్యస్తి భక్తిరనగా కరిశైలనాథ సంసృజ్యతే యది చ దాసజనస్త్వదీయః సంసార ఏష భగవన్నపవర్గ ఏవ आहूयमानमनपाय विभूतिकामैः आलोकुल प्लज गदान्ध्य मनुस्मरेयम् आलोहितां शुकमनाकुलहेतिजालं हैरण्यगर्भहयमेधहविर्भुजत्वां भूयो भूयः पुलकनिचितैरङ्गकैरे दमानाः स्थूलस्थूलान्नयनमुकुलैर्बिभ्रतो बाष्पबिन्दून् धन्याः केचिद्वरद भवतः संसदं भूषयन्तः स्वान्तैरन्तर्विनयैर्निभृतैः स्वादयन्ते पदं ते वरद तव विलोकयन्ति धन्याः मरकतभूधरमातृकायमानं व्यपगतपरिकर्मवारवाणं मृगमदपङ्कविशेषनीलमङ्गम् अनिभृतपरिरम्भैराहितामिन्दिरायाः कनकवलयमुद्रां कण्ठदेशे ददानः फणिपतिशयनीयादुत्थितस्त्वं प्रभाते वरद सततमन्तर्मानसं सन्निधेयाः तुरगविहगराजस्यन्दना नान्दोलिकादि त्वधिकमधिकमन्यामात्मशोभां ददानम् अनवधिकविभूतिं हस्तिशैलेश्वरं त्वाम् अनुदिनमनिमेषैर्लोचनैर्निर्विशेयं निरन्तरं निर्विशतस्तस्त्वदीयम् अस्पुष्टचिन्तापदमाभिरूप्यं सत्यं शपे वारणशैलनाथ वैकुण्ठवासेऽपि न मे विलासः व्यातन्वाना तरुणतुलसीदामभिः स्वामभिख्यां माताङ्गाद्रौ मरकतरुचिरिं पुष्णति मानसेनः भोगैश्चर्यप्रियसहचरैः कापि लक्ष्मीकटाक्षैः भूयः श्यामा भुवनजननी देवता सन्निधात्तम् इति विहितमुदरां वेङ्कटेशेन भक्त्या श्रुतिसुभगमिदं यः स्तोत्रमङ्गीकरोति करिशिखरि विटक्खस्थायिनः कल्पवृक्षात् भवति फलमशेषं तस्य हस्तापचेयम् इति श्रीवरदराज पञ्चाशत् समाप्ता। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।